प्रणम्य शिरसा देवो पितामह महेश्वरो नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणाय दुताहृतम्। देवतानां शिरस्तस्तु गुरूणामास्य संस्थितः वक्षस्तश्चैव विप्राणां शेषे त्वनियमो भवेत्। विष्णुशक्तिसमुत्पन्ने चित्रवर्णे महीतले अनेकरत्नसम्पन्ने भूमिदेवी नमोऽस्तु ते। समुद्रवसने देवी पर्वतस्तनमण्डले नाट्यं करिष्ये भूदेवी पादखादं शमस्व मे। कटीकर्णसमायत्र कूर्परांशशिरस्तथा समुन्नतमुरश्चैव।